श्री गणेशाय नमः। ओम नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्ट विनाशाय पराय परमात्मने। लंबोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचंद्रधरं देवं विघ्नव्यूह विनाशनम्। ओम ह्रां ह्रीं ह्रूं ह्रें ह्रौं ह्राः हेरम्बाय नमो नमः। सर्वसिद्धिप्रदोऽसि त्वं सिद्धिबुद्धिप्रदो भव। चिन्तितार्थप्रदस्त्वं हि सततं मोदकप्रिय। सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः। इदं गणपतिस्तोत्रं यः पठेत् भक्तिमान् नरः तस्य देहं च गेहं च स्वयं लक्ष्मी नर्मुञ्चति। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन् नित्यम् आयुकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशेतानि नामानि त्रियसन्ध्यं ये पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु। विद्यार्थीं लभते विद्यां धनार्थीं लभते धनं पुत्रार्थीं लभते पुत्राणां मोक्षार्थीं लभते गतिं। जपेत् गणपतिस्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यः लिखित्वा ये समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादते। ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तं एकब्रह्म सनातनं एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पे पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पे पूज्यमानं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पे पूज्यमानं नमामि ऋणमुक्तये। नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पे पूज्यमानं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पे पूज्यमानं नमामि ऋणमुक्तये। सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पे पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। ये पठेत् ऋणहरं स्तोत्रं प्रातःकाले सुधी नरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। गजाननाय पूर्णाय सांख्यरूपमयायते विदेहेन च सर्वत्र संस्थिताय नमो नमः। अम्याय च हेरम्ब। परशुधारकाय ते मूषकवाहनायैव विश्वेशाय नमो नमः। अनन्तविभवायैव परेशां पररूपिणे शिवपुत्राय देवाय गुहागर्जाय ते नमः। पार्वतीनन्दनायैव देवानां पालकाय ते सर्वेषां पूज्यदेहाय गणेशाय नमो नमः। स्वानन्दवासिने तुभ्यं शिवस्य कुलदेवता विष्णवादीनां विशेषेण कुलदेवाय ते नमः। योगकाराय सर्वेषां योगशान्तिप्रदाय च ब्रह्मेशाय नमस्तुभ्यं ब्रह्मभूतप्रदाय ते। सिद्धिबुद्धिपते नाथ सिद्धिबुद्धिप्रदायिने मायिने मायिकेभ्यश्च मोहदाय नमो नमः। लंबोदराय वेतुभ्यं सर्वोदरगताय च अमायिने च मायाया आधाराय नमो नमः। गजः सर्वस्य बीजं यत्तेन चिह्नेन विघ्नप योगिंस्त्वां प्रजानन्ति तदाकारा भवन्ति ते। तेन त्वं गजवक्काश्च किं स्तुंस्त्वां गजानन वेदादयो विकुण्ठाश्च शङ्कराद्याश्च देवपः। शुक्राद्यश्च शेषाद्यः स्तोतुं शक्ता भवन्ति नः तथापि संस्तोषि त्वं स्फूर्त्या त्वद्दर्शनात्मना। एवमुक्त्वा प्रणेमुस्तं गजाननं शिवाद्यः स तानुवाच प्रीतात्मा भक्तिभावेन तोषितः। भवत्कृतमिदं स्तोत्रं मदीयं सर्वदं भवेत् पठते शृण्वते चैव ब्रह्मभूतप्रदायकम्। मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलाधरावतंसकं विलासिलोकरञ्जकम् अनायकैकनायकं विनाशितेऽपदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकम्। नतेतरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्झरं नताधिकापदुद्धरम्। सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम्। समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं धरेतरोदरं वरं वरे भवक्तमक्षरम्। कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम्। अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम्। प्रपञ्चनाशभीषणं धनञ्जयातिभूषणं कपोलदानवारणं भजे पुराणवारणम्। नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम्। हृदयन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम्। महागणेश पञ्चरत्नमादरेण योन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम्। अरोगतां दोषतां सुसाहितीं स्पुत्रतां समाहितायुरष्टभूतिमभ्युपेति सोचिरात्। भज गौरीशं गौरीशं भज मन्दमते। जल भव दुस्तर जलति सुतरणं ध्येयं चित्ते शिवहर चरणम्। अन्योपायं नहि नहि सत्यं गयं शङ्कर शङ्कर नित्यं। भज गौरीशं भज मन्दमते। दारापत्यं क्षेत्रं वित्तं देहं गेहं सर्वमनित्यम् इति परिभाव्य सर्वं सारं गर्भवकृत्या स्वप्नविचारं। भज गौरीशं गौरीशं भज मन्दमते। मलवेचित्य पुनरवृत्ति पुनरपि जननी जठरोत्पत्तिः पुनरप्याशाकुलितं जठरं किं नहि मुञ्चसि कथयश्चित्तं। भज गौरीशं गौरीशं भज मन्दमते। मायाकल्पितमेन्द्रं जालं नहि तत् सत्यं दृष्टिविकारं ज्ञाते तत्त्वे सर्वं सारं मा कुरु विषयविचारं। भज गौरीशं गौरीशं भज मन्दमते। रज्जो सर्प ब्रह्मणारोपस्तद्वद् ब्रह्मणि जगदारोपः मिथ्या माया मोहविकारं मनसि विचारे बारं बारं। भज गौरीशं गौरीशं भज मन्दमते। अध्वरकोटि गंगा गमनं कुरुते योगं चेन्द्रियदमनं ज्ञानविहीने सर्वं तेन भवति मुक्तो जन्मशतेन। भज गौरीशं गौरीशं भज मन्दमते। सोऽहं हंसो ब्रह्मो वाहं शुद्धानन्दस्तत्त्वपरोऽहम् अद्वैतोऽहं सङ्गविहीने चेन्द्रिये आत्मनि निखिले लीने। भज गौरीशं गौरीशं भज मन्दमते। शङ्कर किङ्कर मा कुरु चिन्तां चिन्तामणिना विरचितमेतत् य सद्भक्त्या पठति नित्यं ब्रह्मणि लीनो भवति सत्यं। भज गौरीशं गौरीशं भज मन्दमते।